भवत्प्रभावा विदुराहि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनो तत्रोपनन्दाभिदगोपवर्यो जगौ भवत्प्रेरणम् इतः प्रतीच्या विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्या विदाय गौष्ठीनमथ क्षणेन त्वदन्वितत्वज्जननी निविष्ट गरिष्टयानानुगता विचेलुः अनो मनोज्ञध्वनिधेनुपाली खुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षत्राणि प्रपीयनाज्ञायत मार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीश नन्दत् प्रसूनकुन्द प्रमुखद्रुमौघम् अमोदताः शाद्वल सान्द्रलक्ष्म्या हरिन्मणि कुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुकासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितः पर्यवलोकथास्त्वम् अरालमार्गागत निर्मलापा मरालकूजाकृतनर्मलापा निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमाला शबलं गिरिं च लोकस्पृशमुच्च शृङ्गैः गिरिं च गो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागा ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवतीमि तथा तथाविदेस्मिन् विपिने पशव्ये समुत्सुको प्रचारे चरंसरामोथ कुमारकैस्त्वम् ಸಮರ ಗೇಹಾಧಿಪಾತ್ ನಾರಾಯಣ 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 ായണ നാരായണ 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 കൃഷ്ണർപ്പണമസ്തു